प्रजानां शिक्षणम्। दृढवती त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा शाखायां लम्बमानं शवं स्कन्धे आरोप्य यथा पूर्वं मौनेन श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, आये राजन्, एतस्मिन् मध्यरात्रे भूतप्रेतसञ्चारयोग्ये स्थले कस्य उद्देशस्य साधनार्थं भवान् एतावत् भीकरकष्टं सहमानः अस्ति? भवतः लक्ष्यं भवतः दृष्ट्या अत्युत्तममित्येव भासेत, परन्तु तस्य सफलीकरणार्थं भवता चितः मार्गः किम् उचितः अस्ति? यतः बहुवारं विवेकिनः अपि उत्तमं भविष्यति इति मत्वा स्वीकृतात् निर्णयात् दुर्गतिं प्राप्तवन्तः भवन्ति। एतस्य उदाहरणरूपेण महाराजस्य जयचन्द्रस्य कथां श्रावयामि। तां कथां श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। महेन्द्रगिरिराज्यस्य राजा जयचन्द्रः सकलशास्त्राविशारदः, प्रजानुरागी, उत्तमराज्यपरिपालकः च। एकदा सः मन्त्रिणा धीरवर्मणा सह वेषान्तरं धृत्वा नगरसञ्चारं कुर्वन् आसीत्। तदा कस्माच्चित् गृहात् कोलाहलः श्रुतः। अतः राजा तत्र गतवान्। तत्र 10 वर्षीयायाः बालिकायाः गौर्याः आरोग्यं 4 दिनेभ्यः सम्यक् न आसीत्। सङ्क्रान्तिपर्वतकारणतः अनुरोधपूर्वकं स्नानं कारितवन्तः आसन् गृहजनाः। इदानीं तस्याः ज्वरः अधिकः जातः आसीत्। प्रवृत्तं ज्ञात्वा वैद्यः गृहजनान् निन्दन् आसीत्। यदि बालिकायाः आयुः अस्ति तर्हि सा जीवेत् एव। आचारं कदापि न त्यजामः वयम् इति उक्तवान् गृहस्वामी। वैद्यः गृहस्वामिनः अन्धश्रद्धां निन्दन् वैद्योपचारं कृत्वा अदृष्टवशात् महती विपत्तिः निर्गता इति उक्तवान्। विपत्तेः निर्गमनस्य कारणं न अदृष्टम्, अपि च सम्प्रदायस्य आचरणम्। अस्माकम् आचरणात् प्रीताः देवाः अनुग्रहं कृतवन्तः इति उक्तवान् गृहस्वामी। एतत् दृष्टवतः राज्ञः मनः व्याकुलितम् अभवत्। ततः सः प्रासादं निवृत्य धीरवर्मणम् उद्दिश्य, मन्त्रिवर्य, अस्माकं देवस्य प्रजानां महती मूर्खता अस्ति इति भाति। तस्य मूर्खत्वस्य निवारणम् एव अस्माकम् आद्यं कर्तव्यम्। एतस्मिन् विषये भवतः अभिप्रायः कः इति पृष्टवान्। मूढसम्प्रदायात् जनाः मूर्खाः जाताः सन्ति। सम्प्रदायानां युक्तायुक्ततां विमृश्य योग्यनियमान् व्यवहारपथम् आनयामः चेत् वरं स्यात् इति सूचितवान् मन्त्री धीरवर्मा। जयचन्द्रः तस्य सूचनानुसारं नूतनविधीन् कृतवान्, परन्तु एते विधयः जनेभ्यः न अरोचन्त। एते सम्प्रदायविरोधिनियमाः इति कारणतः जनाः कुपिताः। ते सर्वे सम्मिल्य विनायकं प्रजाप्रतिनिधिरूपेण राज्ञः समीपं दूतकार्यार्थं प्रेषितवन्तः। विनायकः जयचन्द्रं दृष्ट्वा, प्रभो, प्राचीनकालात् अस्माभिः आचर्यमाणः सम्प्रदायः दोषयुक्तः इति भवता उक्तम् अस्ति। शीघ्रातिशीघ्रं यदि एतान् विधीन् भवान् न निवारयति तर्हि जनाः विद्रोहार्थम् उद्युक्ताः भविष्यन्ति इति जागरणवचनानि उक्त्वा ततः प्रस्थितवान्। जयचन्द्रः अत्यन्तं कुपितः जातः। सः विनायकं बन्धुम् उद्युक्तः अभवत्। तदा धीरवर्मा तं सान्त्वयित्वा उक्तवान्, प्रभो, मृगमरीचिकायाः जलं वा पातुं शक्येत, परन्तु मूर्खाणां सम्मुखीकरणं दुस्साध्यम्। विनायकस्य बन्धनं यदि भवति तर्हि सर्वे जनाः उद्विग्नाः भविष्यन्ति।
तदा तैः राजविरोधः क्रियते एव इति उक्तवान्। तर्हि प्रजानां मूर्खत्वं सहनीयं किम्? मुग्धजनानां प्राणापायस्य परिस्थितिं दृष्ट्वा अपि तूष्णीं स्थातव्यं किम्? एतस्य देशस्य महाराजः सन् अहं किमपि कर्तुम् अशक्तः किम्? इति पृष्टवान् जयचन्द्रः। धीरवर्मा किञ्चित् कालं चिन्तयित्वा विनायकम् आहूय अस्माकं नूतनविधीनां तात्कालिकनिष्कासनं भविष्यति। प्रथमं भवान् उत्तमरीत्या विद्याभ्यासं करोतु। भवतः विद्याभ्यासः यदा पूर्णः भविष्यति तदा अपि यदि एते विधयः अर्थहीनाः इति भवतः भाति तर्हि तान् निवारयिष्यामः इति उक्तवान्। विनायकः तत् अङ्गीकृतवान्। 5 वर्षाणि यावत् सः अत्यन्तं श्रद्धया विद्याभ्यासं कृतवान्। अनेकनूतनान् विषयान् ज्ञात्वा सः महाराजं द्रष्टुम् आगतवान्। इदानीन्तनः अभिप्रायः कः भवतः? इति पृष्टवान् जयचन्द्रः। सम्प्रदायस्य नाम्नि देशे अनेके निरर्थकाः आचाराः प्रचलन्ति। तान् यावत् न निवारयामः तावत् देशस्य अभिवृद्धिः न भविष्यति इति उक्तवान् विनायकः। अहो, ज्ञातव्यं विचारम् एव ज्ञात्वा आगतवान् अस्ति भवान्। इतः परं तेषां नियमानाम् अन्वयकरणं भवतः दायित्वम् इति ससन्तोषम् उक्तवान् जयचन्द्रः। तस्मात् मम कः लाभः? इति पृष्टवान् विनायकः। भवते योग्यम् अधिकारपदवीं दापयामि। मासिकवेतनत्वेन 1,000 सुवर्णनाणकानि दास्यन्ते इति उक्तवान् जयचन्द्रः। प्रभो, अहम् एतस्य प्रदेशस्य प्रतिनिधिः। भवान् एतस्य देशस्य प्रतिनिधिः अस्ति। मम एव 1,000 सुवर्णनाणकात्मकं वेतनं यदि स्यात् तर्हि भवतः वेतनं कियत्? इति पृष्टवान् विनायकः। तस्मात् पश्चात् जयचन्द्रः बहु कुपितः जातः। उच्चध्वनिना सः उक्तवान्, बहुभ्यः शतकेभ्यः मम पूर्वजाः एतस्य देशस्य परिपालनं कृतवन्तः सन्ति। अहम् एतस्य देशस्य राजा अस्मि। आवयोः तोलनं किं साधु? इति पृष्टवान्। तदा विनायकः किञ्चित् विहस्य, जन्मतः भवान् राजा, प्रजाभिः प्रतिनिधिरूपेण चितः अस्मि अहम्। प्रजाः विना चिन्तनं भवति श्रद्धां प्रदर्शयन्ति इत्यतः भवान् राजा जातः। अन्धश्रद्धानां निवारणार्थम् एव भवान् विधिं कृतवान्। एवं चेत् अन्धश्रद्धा पोषितं भवदीयं पारम्पर्यशासनं गच्छेत् एव खलु? इति पृष्टवान्। जयचन्द्रः दिग्भ्रान्तः जातः। तेन किं करणीयम् इति न ज्ञातम्। सः मन्त्रिणम् आह्वातुम् भटं प्रेषितवान्। धीरवर्मा आगत्य विषयम् अवगत्य विनायकम् उद्दिश्य, भवतः विचारः सकारणः एव अस्ति। एतस्मिन् विषये जनानाम् अभिप्रायः ज्ञातव्यः। यदि तेषाम् अभिप्रायः भवतः अनुकूलकरः भविष्यति तर्हि महाराजः वानप्रस्थाश्रमम् अङ्गीकृत्य भवते सिंहासनं दास्यति। परन्तु अत्र कश्चन नियमः अस्ति यत् अस्माकं देशस्य सर्वेऽपि जनाः भवान् इव यदा विद्यावन्तः भविष्यन्ति तदा एव राजा तेषाम् अभिप्रायं पुरस्कृत्य सिंहासनं त्यक्ष्यति इति उक्तवान्। तच्छ्रुत्वा विनायकः, सर्वेषां विद्याभ्यासस्य व्यवस्थापनं सामान्यः विचारः न, तत्साध्यं कार्यम् अपि न। अतः अहम् अधिकारी सन् 1,000 सुवर्णनाणकानि मासिकवेतनरूपेण प्राप्तुम् एव इच्छामि इति उक्त्वा ततः प्रस्थितवान्। एतत् दृष्ट्वा आश्चर्यचकितः राजा मन्त्रिणम् उक्तवान्, भवान् किम् इन्द्रजालं कृतवान् इति न जाने। विनायकः भवद्वचनं मौनेन अङ्गीकृतवान्। परन्तु मम सिंहासनत्यागविषये भवान् कथं तस्मै वचनं दत्तवान् इति तु आश्चर्यस्य विषयः इति। प्रभो, अविद्यावन्तः मूर्खाः एव भवन्ति। ते मूढसम्प्रदायेषु एव विश्वसन्ति।
राजवंशस्थैः एव राज्यपरिपालनं करणीयम् इति चिन्तनं तेषु अन्धविश्वासेषु अन्यतमम्। विनायकः स्वविचारस्य समर्थनं यावत् वा करोतु, जनाः तं राजप्रतिनिधिरूपेण न अङ्गीकुर्युः एव। एतं विचारं जानन् एव अहं तथा आश्वासनं दत्तवान् इति उक्तवान् मन्त्री। तदा राजा किञ्चित् चिन्तयित्वा, यदि अस्माकं देशे सर्वैः योग्या विद्या लभ्येत, तर्हि ते अज्ञानान्धकारात् बहिरागत्य मूढसम्प्रदायान् त्यजेयुः। तदा विनायकः अपि राजा भवितुं शक्नुयात्। सः किमर्थं तथा प्रयत्नं न कृतवान् इति पृष्टवान्। तच्छ्रुत्वा धीरवर्मा हसन्, प्रभो, भवान् सकलशास्त्रपारङ्गतः अस्ति। यदा कदापि भवतः मनसि वंशपारम्पर्यशासनम् असाधु इति भावः आगतः किम् इति तत् उत्तरं श्रुत्वा जयचन्द्रः चकितः सन् तूष्णीम् आसनात् उत्थाय निर्गतवान्। वेतालः एवं कथां श्रावयित्वा, राजन्, विनायकः जनैः इच्छितः प्रतिनिधिः। स्वस्य विद्याभ्यासानन्तरं राजा भवितुं प्रयत्नं कृत्वा अन्ते सहस्रसुवर्णनाणकात्मकं मासिकवेतनम् अङ्गीकृत्य राजास्थाने अधिकारी सन् कार्यं कर्तुं निर्णीतवान्। एवं किमर्थं निर्णीतं तेन? यदा मन्त्री धीरवर्मा पारम्पर्यशासनं मूढसम्प्रदायः इति भवतः मनसि आगतं किम् इति प्रश्नं कृतवान्, तदा किमर्थं जयचन्द्रः आसनात् उत्थाय मौनेन निर्गतवान्? एतेषां सन्देहानाम् उत्तरं जानन् अपि यदि भवान् न वदेत्, तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति अवदत्। तदा त्रिविक्रमः उक्तवान्, विशेषविद्याभ्यासं कृतवान् अपि मानवः स्वार्थं न त्यजति। सामान्यविद्या प्राप्ता चेत् ज्ञानं वर्धेत, किन्तु निस्वार्थादयः गुणाः तु न वर्धन्ते। विनायकः सामान्यविद्यां प्राप्य आगतवान्, अतः एव सः राजत्वं प्राप्तुम् इष्टवान्। सर्वान् विद्यावतः करोति चेत् भवान् राजत्वं प्राप्तुम् अर्हति इति मन्त्री सूचितवान्। देशे या सामान्यविद्या अस्ति सा सर्वैः प्राप्ता चेत् राजत्वाकाङ्क्षिणां संख्यायां वृद्धिः भवेत्। ते मम स्पर्धिनः भवेयुः। देशस्य स्थितेः तु परिवर्तनं न भविष्यति। अतः सहस्रं सुवर्णनाणकानि प्राप्य राजोद्योगित्वेन जीवनयापनम् एव वरम् इति निश्चित्य विनायकः उद्योगम् अङ्गीकृतवान्। राजा मन्त्रिणः प्रश्नं श्रुत्वा उत्थाय गतवान् यत् तस्यापि कारणम् अस्ति। वंशपारम्पर्येण सिंहासनं यत् प्राप्यते तत्र जनानाम् अन्धश्रद्धा अपि प्रमुखं कारणम् इत्यंशः तेन ज्ञातः आसीत्। अतः एव उत्तरं किमपि अवदन् सः सम्मतिसूचकं मौनम् अवलम्ब्य ततः उत्थाय गतवान् इति। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः वेतालः ततः अदृश्यः भूत्वा वृक्षस्य शाखाम् अवलम्बितवान्।